गणेश्वरो गणक्रीडो गणनाथो गणाधिपक एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोदामोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो जनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः संमितोऽमिततः कूष्माण्डसामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तखस्थः सूर्यमण्डलमध्यगः कराहतित्वस्तसिन्धुसलिलः पुषदन्तभिति उमाङ्ककेलिकुतुकी मुक्तिदः कुलपावनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहत दैत्यश्रीः पादाहतिजितक्षितियः सद्यो जातघस्वर्णमुञ्जमेखली दुर्निमित्तहृत् दुःस्वप्नहृत् प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थितगः चित्राङ्गः श्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्था पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिध्वजी देवदेवः स्मरः प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभुः शम्भुतेजाः शिवाशोकहारी गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा कमेणर्घाककुप्सुतियः निप्रानन्दकुम्भश्चिद्व्योमभालः सत्यशिरोरुहः जगज्जन्मलयोन्मेषनिमेषो जज्ञर्कसोमदृक् गिरीन्द्रैकरदो धर्माधर्मुष्ठः सामबृंहितक् ग्रहर्क्षदशनो वाणी जिह्वो वासवनासिकः भ्रूमभ्यसंस्थितकरो ब्रह्मविद्यामदोदकः कुलाचलांसक सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजक सर्पाङ्गुलीकस्तारकानखः
व्योमनाभिः श्रीहृदयो मेरुपृष्ठो चर्णवोदरः कृक्षिस्थयक्षगन्धर्वरक्षकिन्नरमानुषः पृथ्वीकटियः सृष्टिलिङ्गः शैलोरुदस्रजानुकः पातालजङ्घुमुनिपात्कालाङ्गुष्ठस्त्रयीतनुः ज्योतिर्मण्डललाङ्गुलो हृदयालाननिश्चल हृत्पद्मकर्णिकाशाली वियत्केलिसरोवरः सद्भक्तध्याननिगडः पूजावारिनिवारितः प्रतापी काश्यपो मन्तागणको विष्टपी बली यशस्वी धार्मिको जेता प्रथमः प्रमथेश्वरः चिन्तामणिर्द्वीपपतिः कल्पतरुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोद्धृतपदो ज्वालिनी मौलिलालितजः नन्दानन्दितपीठश्रीर्भोगदो भूषितासन सकामदायिनी पीठः स्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्यानित्यावतंसि तथा सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः लिपिपद्मासनाधारो वह्निधामत्रयालयः उन्नतप्रदो गूढगुल्फः संवृतपार्षिकः पीनजङ्घः श्लिष्टजानुः स्थूलोरुहपृन्नमत्कटिः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्टोलम्बनासिकः भग्नवामरदस्तुङ्गसव्यदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः सबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्रः सर्प्ययज्ञोपवीतवान् सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धः सर्पराजोत्तरच्चदा रक्तो रक्ताम्बरधरो रक्तमाला विभूषणः रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः श्वेतथः श्वेताम्बरधरः श्वेतमाला विभूषणः श्वेतातपत्ररुचिरः श्वेतचामरवीजितधर सर्वाभयवसङ्कूर्मः सनवलक्षणलक्षितः सर्वापरलशोभाख्यः सनवशोभा सन्मुखः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वदेववरः शारङ्गी बीजपुरी गदाधरः शुभाङ्गोलोकसारङ्गः सुतन्तुस्तन्तुवर्धनः किरीटी कुण्डलीहारी वनमाली शुभाङ्गदः इक्षुचापधरः शूलिचक्रपाणीय सरोजभृत्पाशी धृतोत्पलः शालिमञ्जरी भृत्स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरोद्रानमुद्गावान्मुद्गरायुधः पूर्णपात्रीकम्बुधरो विधृताङ्कुशमूलकः करस्थाम्रथुलश्च्यूतकलिका भृत्कुठारवान्
पुष्करस्थः स्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरी नाथो विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वाङ्गो दक्षिणो मामहेश्वरः महीवराह वामाङ्गो रतिकन्दर्प पश्चिमः आमोदमोद जननः सप्रमोद प्रमोदनः संवर्धित महावृद्धिरुद्धि सिद्धि प्रवर्धनः दन्तसौमुख्य सुमुख कान्तिकन्दलिताश्रयः मदनावत्याश्रितान्द्रियकृतवैमुख्य दुर्मुखः विघ्नसम्पल्लवः पद्मः सर्वोन्नतमदात्रवः विघ्नकृन्निम्न चरणो द्राविणी शक्तिसत्कृतः तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृ मोहिनी मोहनो भोगदायिनी कान्तिमण्डनः कामिनी कान्तवक्त्र श्रीरधिष्ठितवसुन्धरः वसुधारामदो नादो महाशङ्खनिधि प्रियः नमद्वसुमती माली महापद्मनिधिः प्रभुः सर्वसद्गुरुसंसेव्य शोचिष्केश हृदाश्रयः ईशानमूर्धा देवेन्द्रशिखः पवननन्दनः प्रत्युग्रनयनो दिव्यो दिव्यास्त्रशतपर्वतृक् ईरावतादि सर्वाशावारणो वारणप्रियः वक्त्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जय परिकरो विजया विजयावहः अजयार्चितपादाब्जो नित्यानन्दवनस्थितः विलासिनी कृतोल्लासः शौण्डी सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलः जप्नानाश्रयः प्रियाधारयिज्जा शक्तिनिषेवितः सुभगा संश्रितपदो ललिताश्रयः कामिनी पालनः कामकामिनी केलिलालितः सरस्वत्याश्रयो गौरीनन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः